आगमार्थं तु देवानां गमनार्थं तु रक्षसां घण्टारवं करोम्यादौ देवताह्वानलाञ्छनम् ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम् अगजानन पद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानां एकदन्तमुपास्महे श्रीविघ्नेश्वराय नमः। अस्मिन् हरिद्राबिम्बे सुमुखं श्रीविघ्नेश्वरं ध्यायामि। श्रीविघ्नेश्वराय नमः आवाहयामि। श्रीविघ्नेश्वराय नमः आसनं समर्पयामि। श्रीविघ्नेश्वराय नमः अर्घ्यं समर्पयामि। श्रीविघ्नेश्वराय नमः पाद्यं समर्पयामि। श्रीविघ्नेश्वराय नमः औपचारिकस्नानं समर्पयामि। श्रीविघ्नेश्वराय नमः स्नानानन्तरम् आचमनीयं समर्पयामि। श्रीविघ्नेश्वराय